यस्थूलसूक्ष्मभेदेन विश्वं व्याप्य व्यवस्थितः। अखण्ड चिद्रूपाय तत्पुरुष नमोऽस्तु ते। न कर्मणा न विद्यया न योगेन न तपसा प्राप्यते केवलं भक्त्या तत्पुरुष नमोऽस्तु ते। यः शिवः शाश्वतो देवो भक्तानां भयभञ्जनः शरणागत दीनार्त तत्पुरुष नमोऽस्तु ते। एतत् तत्पुरुषाष्टकं पठेद्यः श्रद्धयान्वितः स मुक्तः सर्वपापेभ्यः शिवलोके महीयते। तत्पुरुषाय विद्महे महादेवाय।